सर्वेभ्यः सुप्रभातम्। तर्कभाषा कक्षां प्रति सर्वेषां हार्दं स्वागतम्। आदौ मङ्गलाचरणं कुर्मः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यरसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेष। पूर्वतन कक्षायां वयम् अनुमानखण्डे अन्वय व्यतिरेके केवलान्वयी केवल व्यतिरेके इति विषये पठन्तः आस्म। अयं श्लोकः उक्तः, तस्य विषये कश्चन सन्देहः पूर्वतनकक्षायां पृष्टः। व्याप्यव्यापकभावो हि भावयोर्यादृश्यते तयोरभावयोस्तस्मात् विपरीतः प्रतीयते। अन्वये साधनं व्याप्यं साध्यं व्यापकमिष्यते। साध्याभावः अन्यथा व्याप्यः व्यापकः साधनात्ययः। व्याप्यस्य वचनं पूर्वं व्यापकस्य ततः परम्। एवं स्फुटीकृता व्याप्तिः स्फुटीभवति तत्त्वतः इति। अत्र कश्चन सन्देहः पृष्टः आसीत्। सन्देहः सम्यक् अवगतः इति चिन्तयामि, मया सम्यक् अवगतः इति। अन्वयव्याप्तौ साधनं व्याप्यं भवति, साध्यं व्यापकं भवति। व्यतिरेकव्याप्तौ अन्यथा भवति, नाम साध्याभावः व्याप्यः भवति, साधनाभावः व्यापकः भवति इति अस्मिन् श्लोके उक्तमस्ति। किन्तु एतत् सर्वत्र अनुमानेषु भवति इति नियमः नास्ति। यथा अन्वयव्याप्तौ वा व्यतिरेकव्याप्तौ वा यत्र एकमेव सम्भवति, यथा सर्वम् अभिधेयं प्रमेयत्वात् इति यदि वयम् अनुमानं स्वीकुर्मः, तत्र तस्य व्यतिरेकः वक्तुमेव न शक्यते। व्यतिरेकः एव यदा वक्तुं न शक्यते तदा साध्याभावः साधनाभावः इत्यादिकम् अपि वयं वक्तुं न शक्नुमः। उदाहरणार्थं सर्वम् अभिधेयं प्रमेयत्वात् इति अनुमानं यदि स्वीकुर्मः, तत्र हेतुः प्रमेयत्वं। प्रमेयत्वाभावः अस्माभिः वक्तुं न शक्यते, साधनाभावः तत्र नास्ति। अतः अयं श्लोकः यः उक्तः केवलं सामान्यतः एव उक्तः इति अवगन्तव्यम्। विशिष्य एकैकं यदि अनुमानं स्वीकुर्मः कुत्रचित् एतत् न सम्भवति, तथा प्रमेयत्वाभावः इत्यादिकम्। अतः एतत् सामान्यतः एव कथनं श्लोकस्य इति अवगन्तव्यम्। प्रायः सन्देहः परिहृतः इति चिन्तयामि। यदि स्पष्टं नास्ति पुनः कृपया पृच्छन्तु। नन्दिनी महोदय, सन्देहः परिहृतः इति चिन्तयामि। स्पष्टमस्ति महोदय। धन्यवादः। अत्र एतावत्पर्यन्तं यदुक्तम् अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी इति, ततः अग्रे सः कथयति, एतेषाञ्च अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी हेतूनां मध्ये यः हेतुः अन्वयव्यतिरेकी सः पञ्चरूप उपपन्नः एव स्वसाध्यं साधयितुं क्षमते, न तु एकेनापि रूपेण हीनः। तानि पञ्चरूपाणि पक्षधर्मत्वं, सपक्षेसत्वं, विपक्षाद् वा अवृत्तिः, अबाधितविषयत्वम्, असत्प्रतिपक्षत्वं च। एतानि रूपाणि धूमत्वादौ अन्वयव्यतिरेकिणि हेतौ विद्यन्ते। तथा हि धूमवत्वं पक्षस्य पर्वतस्य धर्मः, पर्वते विद्यमानत्वात्। एवं सपक्षे सत्वं, सपक्षे महानसे विद्यते इत्यर्थः। विपक्षात् महाह्रदात् व्यावृत्तिः तत्र नास्ति इत्यर्थः। एवं अबाधितविषयत्वं धूमवत्वं, तथा हि धूमवत्वस्य हेतोः विषयः साध्यः धर्मः अग्निमत्वं, तच्च केनापि प्रमाणेन न बाधितं न खण्डितम् इत्यर्थः।
एवम् असन् प्रतिपक्षः यस्य इति असत् प्रतिपक्षः हेतुः धूमवत्वम् तथा हि साध्य विपरीत साधकं हेत्वन्तरं प्रतिपक्ष इत्युच्यते स च धूमवत्वे हेतौ नास्त्येव अनुपलम्भात् तदेवं पञ्चरूपाणि धूमवत्वे विद्यन्ते तेन एतद् धर्मवत्वम् अग्निवत्वस्य साधकम् इति सः कथयति। पूर्वं किमुक्तम् अन्वयव्यतिरेके केवलान्वये केवलव्यतिरेके इति त्रयः हेतवः उक्ताः। तत्र त्रिषु हेतुषु यः हेतुः अन्वयव्यतिरेकी अस्ति सः पञ्चरूप उपपन्नः एव भवेत् इति उच्यते। पञ्चरूपाणि कानि इति चेत् सः अत्र कथयति पक्षधर्मत्वं सपक्षसत्वं विपक्ष असत्वम् इति वयं सरलतया ज्ञातुं शक्नुमः। पक्षधर्मत्वं सपक्षसत्वं विपक्ष असत्वम् अबाधित विषयत्वम् असत्प्रतिपक्षत्वं च इति एतानि पञ्चरूपाणि हेतुः पञ्चरूप उपपन्नः भवेत् इति न्यायशास्त्रे कथयन्ति। एतानि रूपाणि धूमत्वादौ यद्धूमत्वमस्ति तद् अन्वयव्यतिरेकि वयं जानीमः। धूमत्वम् अस्ति चेतेव तत्र वह्निः अस्माभिः दृष्टा, धूमः अस्ति चेतेव वह्निः, धूमः नास्ति वह्निर्नास्ति इति अन्वयव्यतिरेकः अस्माभिः दृष्टः। धूमः अस्ति चेत् वह्निरस्ति, धूमः नास्ति वह्निरपि नास्ति इति ज्ञातम् अस्माभिः। तत् कथम् इति सः निरूपयति। पञ्चरूपाणि कानि पक्षधर्मत्वं सपक्षसत्वं विपक्ष असत्वम् अबाधित विषयत्वम् असत्प्रतिपक्षत्वं च। तत्र पक्षधर्मत्वम् इति उक्तम्, पूर्वम् अस्माभिः पठितमेव अस्ति। धूमवत्वं पक्षस्य पर्वतस्य धर्मः, पर्वते विद्यमानत्वात्। यद् धूमवत्वम् अस्ति हेतुः यः अस्ति सः पक्षस्य पर्वतस्य धर्मः। पर्वते धूमः दृश्यते, अतः सः पक्षस्य नाम पर्वतस्य धर्मः पर्वते विद्यमानत्वात्। धूमः पर्वते अस्ति, अतः पक्षधर्मत्वं तत्र हेतौ आगतम्। एतानि पञ्चरूपाणि यानि सन्ति तानि हेतोः, यः हेतुः इत्युक्तम्। एतानि अतः रूपाणि पक्षधर्मत्वं सपक्षसत्वं विपक्ष असत्वम् अबाधित विषयत्वम् असत्प्रतिपक्षत्वं कस्य इत्युक्ते हेतोः भवेत्, अवश्यं भवेत्। सः पञ्चरूप उपपन्न एव सर्वदा अवश्यं भवेत् इत्येव। तस्य अग्रिमं सः वदति सपक्षसत्वम् इति। तत्र सपक्षः नाम कः इति अग्रे सः अत्रैव वदिष्यति। अग्रिमपुटे अस्ति तत् प्रायः। अत्र वदति सः निश्चित साध्यधर्मा धर्मी सपक्षः यथा अत्रैव महानसः। निश्चित साध्यवान् सपक्षः इति सरलतया वयं ज्ञातुं शक्नुमः। यथा महानसः, यत्र साध्यं निश्चितमस्ति सः सपक्षः इत्युच्यते। पर्वते अस्माकं साध्यसन्देहः अस्ति, वह्निः अस्ति वा न वा इति सन्देहः अस्माकम् अस्ति। किन्तु महानसे पाकशालायाम् अस्माकं सन्देहः नास्ति तस्य विषये, साध्यस्य विषये। तत्र साध्यं निश्चितम्, अतः निश्चितसाध्यवान् सः सपक्षः इति उच्यते। अग्रिम रूपमस्ति विपक्ष असत्वम् इति। तत्र विपक्षः नाम कः इत्युक्ते निश्चितसाध्य अभाववान् विपक्षः। यथा ह्रदः, यः जलाशयः अस्ति तत्र निश्चितसाध्याभावः अस्माकम् अस्ति,
जलाशये कदापि अग्निः न भवति। साध्यः वह्निः। वह्नि अभावः निश्चितः। साध्याभावः निश्चितः। कुत्र? हृदे जलाशये। तादृशः यः निश्चितसाध्याभावः सः कः? विपक्षः इति उच्यते। सः सपक्षः नाम निश्चितसाध्यवान्, विपक्षः निश्चितसाध्याभाववान्। अत्र यदि पञ्चरूपाणि एवमिति पश्यामः, सपक्षे सत्त्वं, सपक्षे महानसे विद्यते इत्यर्थः। तदेव अत्र उक्तम्। पञ्चरूपाणि यानि सन्ति, प्रथमं रूपं पक्षधर्मत्वं, सपक्षसत्त्वं, विपक्ष असत्त्वम्, अबाधितविषयत्वम्, असत्प्रतिपक्षत्वं च। प्रथमं रूपम् अस्माभिः ज्ञातं, पक्षधर्मत्वम् इति। द्वितीयं सपक्षसत्त्वम्। अयं धूमः सपक्षे अवश्यं भवेत्। सपक्षः नाम कः? महानसः। एवं सपक्षे सत्त्वं, सपक्षे महानसे विद्यते इत्यर्थः। एतत् स्पष्टमेव अस्ति। विपक्ष अवृत्तित्वं च। विपक्षे अपि न भवेत् धूमः। विपक्षः कः? महाह्रदः। विपक्षात् महाह्रदात् व्यावृत्तिः तत्र नास्ति इत्यर्थः। महाह्रदे तु धूमः कदापि भवितुं नार्हति। अतः विपक्ष असत्त्वमपि आगतम्, अवृत्तित्वमपि आगतम्। अवृत्तिः असत्त्वं सर्वं समानार्थकम्। वृत्तिः नाम विद्यमानमिति, अवृत्तिः अविद्यमानम्। एवम् अबाधितविषयं धूमत्वम्। अबाधितविषयत्वं कथम् इति सः निरूपयति। तथा हि धूमवत्वस्य हेतोः विषयः साध्यः धर्मः अग्निमत्वम्। तच्च केनापि प्रमाणेन न बाधितं न खण्डितम् इत्यर्थः। अयं यः हेतुः अस्ति सः अबाधितविषयः भवेत्। धूमवत्वम् अबाधितविषयः। कथं? धूमवत्वस्य हेतोः यः विषयः नाम साध्यः धर्मः अग्निमत्वम्, वह्निमत्वम्। तच्च वह्निमत्वं केनापि प्रमाणेन न बाधितं न खण्डितम् इत्यर्थः। वह्निः अस्ति इति तु अस्माभिः प्रत्यक्षेणैव गृह्यते खलु। अतः अन्येन प्रमाणेन तस्य बाधः इत्यादिकं न सम्भवति। अतः अबाधितविषयत्वं तस्य हेतोः धूमवत्वस्य अस्ति। तथैव असत्प्रतिपक्षत्वं च। तत्र सत्प्रतिपक्षः नाम कः इति विषये वयम् अग्रे पश्यामः। प्रतिपक्षः इति वयं प्रसिद्धं जानीमः एव। नाम विरोधपक्षः अस्ति चेत् सः प्रतिपक्षः इति। सत्प्रतिपक्षः नाम विरोधपक्षः अस्ति इति। सन् प्रतिपक्षः सत्प्रतिपक्षः, विरोधपक्षः अस्ति इति। वयं भारते प्रजाप्रभुत्वेपि जानीमः। विरोधपक्षः अस्ति, सन् प्रतिपक्षः। तत्र न्यायशास्त्रेपि तथैव उच्यते। सत्प्रतिपक्षः इति तस्य नाम। असत्प्रतिपक्षः इत्युक्ते विरोधपक्षः न भवेत्, सः असत्प्रतिपक्षः। अत्र न्यायशास्त्रे कथम् असत्प्रतिपक्षत्वम् उच्यते? एवम् असन् प्रतिपक्षः यस्य अस्ति, असत्प्रतिपक्षः हेतुः धूमवत्वम्। धूमवत्वम् इति यः हेतुः उक्तः तस्य कोऽपि प्रतिपक्षः नास्ति। अतः सः असत्प्रतिपक्षः। असन् प्रतिपक्षः यस्य अस्ति सः असत्प्रतिपक्षः हेतुः धूमवत्वम्। प्रतिपक्षः नाम कः? तस्य लक्षणं किम्? तथा हि साध्यविपरीतसाधकं हेत्वन्तरं प्रतिपक्षः इत्युच्यते। साध्याभावसाधकं हेत्वन्तरं यदि अस्ति सः प्रतिपक्षः इत्युच्यते। स च धूमवत्वे हेतुः नास्त्येव, अनुपलब्धा। सः एतत् कथयति। अत्र अस्माकं हेतुः धूमवत्वम्। साध्यो वह्निः। साध्यविपरीतसाधकं नाम साध्याभावसाधकं
हेत्वन्तरं यदि अस्ति सः सत्प्रतिपक्षः इत्युच्यते। स च धूमवत्वे हेतौ नास्त्येव अनुपलब्धात्। यदि वन्यभावसाधकम् अन्यत् किमपि स्यात्, अन्या कोऽपि हेतुः स्यात्, तदा वयं प्रतिपक्षः अस्ति इति वदेम, सत्प्रतिपक्षः अस्ति इति। अत्र तु साध्यविपरीतसाधकं हेत्वन्तरं तादृशं धूमवत्वे हेतु नास्ति, अनुपलम्भात् न प्राप्यते। तादृशं वक्तुं न शक्नुमः। तदेवं पञ्चरूपाणि धूमवत्वे विद्यन्ते। कानि पञ्चरूपाणि? पक्षधर्मत्वं, सपक्षसत्वं, विपक्ष असत्वम्, अबाधितविषयत्वम्, असत्प्रतिपक्षत्वं च इति पञ्चरूपाणि धूमवत्वे विद्यन्ते। तेन एतद्धर्मवत्वम् अग्निमत्वस्य साधकम्। एतानि पञ्चरूपाणि यानि सन्ति, एतद्धर्मवत्वं किं साधयति? अग्निमत्वम्, वह्निमत्वं साधयति। तेन एतद्धर्मवत्वम् अग्निमत्वस्य साधकम्। अग्नेः पक्षधर्मत्वं हेतोः पक्षधर्मताबलात् सिद्ध्यति। अत्र पूर्वमपि उक्तं, पूर्वतनपुटे अग्नेः पक्षधर्मत्वं हेतोः पक्षधर्मताबलात् सिद्ध्यति इति उच्यते। पक्षधर्मत्वमस्ति कस्य? हेतोः। हेतुः धूमवत्वम्। धूमवत्वं पक्षे पर्वते अस्ति, तस्य पक्षधर्मत्वं सिद्ध्यति। कथं? तत्र पक्षधर्मता इति कश्चन विषयः अस्ति इति नैयायिकाः कथयन्ति। अग्नेः पक्षधर्मत्वं हेतोः नाम अग्निः साध्यः, तस्य पक्षधर्मत्वं कथं सिद्ध्यति? हेतोः पक्षधर्मताबलात् सिद्ध्यति। कथमिति सः निरूपयति। तथा हि अनुमानस्य द्वे अंगे, व्याप्तिः पक्षधर्मता च। तत्र व्याप्त्या साध्यसामान्यस्य सिद्धिः। पक्षधर्मताबलात् साध्यस्य पक्षसम्बन्धित्वं विशेषः सिद्ध्यति। पर्वतधर्मेण धूमवत्वेन वह्निरपि पर्वतसम्बद्ध एव अनुमीयते। अन्यथा साध्यसामान्यस्य व्याप्तिग्रहादेव सिद्धेः कृतम् अनुमानेन। द्वे अंगे इत्युक्तम् अनुमानस्य, व्याप्तिः पक्षधर्मता च। तत्र व्याप्त्या साध्यसामान्यस्य सिद्धिः। व्याप्तिं वयं जानीमः, यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिं वयं जानीमः। तत्र व्याप्त्या साध्यसामान्यस्य सिद्धिः। साध्यसामान्यं वह्निसामान्यं सिद्ध्यति। कथं सिद्ध्यति? यत्र यत्र धूमः तत्र तत्र वह्निः इति वदामः। यत्र धूमः अस्ति तत्र अग्निरपि अस्ति इति सामान्यतः एव साधनं क्रियते। किन्तु तेन पर्वतेऽपि अस्ति इति अग्रिमसोपानं तद्। किन्तु सामान्यतः किं सिद्ध्यति? व्याप्त्या साध्यसामान्यम्। अस्तु, धूमः अस्ति तर्हि वह्निः अस्ति इति सामान्यतः सिद्ध्यति। पक्षधर्मताबलात् साध्यस्य पक्षसम्बन्धित्वं विशेषः सिद्ध्यति। पक्षधर्मता अस्ति चेत् साध्यस्य वह्नेः पक्षसम्बन्धित्वं, पर्वतसम्बन्धित्वम् इति विशेषः सिद्ध्यति। तत् कथं विशेषः तेन साध्यते इत्युक्ते अनुमीयते, अनुमानं क्रियते। पर्वतधर्मेण धूमवत्वेन वह्निरपि पर्वतसम्बद्धः, धूमः पर्वतधर्मः, तेन तद्बलेन वह्निरपि पर्वतसम्बद्धः एव इति अनुमानं क्रियते। पर्वतो वह्निमान् धूमः इति अनुमानं क्रियते। अन्यथा साध्यसामान्यस्य व्याप्तिग्रहादेव सिद्धेः कृतम् अनुमानेन इति व्यङ्ग्यं करोति। साध्यसामान्यं नाम वह्निः व्याप्तिग्रहादेव इति सिद्ध्यति चेत्, व्याप्तिग्रहादेव वह्निः सिद्धः इति चेत् अनुमानेन किं कृतं? किमपि न कृतम् इति व्यङ्ग्येन अत्र कथयति। अतः
केवलं व्याप्त्या सिद्ध्यति इति न वक्तव्यं। पक्षधर्मताबलात् विशेषः सिद्ध्यति। अनुमानं क्रियते पर्वतो वह्निमान् धूमात् इति। नो चेत् केवलेन व्याप्त्या एव साध्यसामान्यं सिद्ध्यति चेत् अनुमानस्य आवश्यकता एव न भवति। अतः अनुमानस्य अङ्गद्वयं व्याप्तिः पक्षधर्मता च। व्याप्त्या साध्यसामान्यं सिद्ध्यति, पक्षधर्मताबलेन साध्यविशेषः सिद्ध्यति। अत्र तदनन्तरं सः कथयति, पूर्वम् अस्माभिः यत् पठितं पञ्चरूप उपपन्नः इति, सः सद्धेतुः इत्युच्यते। सः समीचीनः सद्धेतुः, समीचीनः हेतुः। यः तु अन्यः, यस्त्वन्यः अन्वयव्यतिरेकी हेतुः, सः सर्वः पञ्चरूपोपपन्न एव सद्धेतुः। अन्यथा हेत्वाभासः अहेतुरिति यावत्। केवलान्वयी चतुरूपोपन्न एव स्वसाध्यं साधयति। तस्य हि विपक्षाद् वा अवृत्तिर्नास्ति, विपक्षाभावात्। केवलव्यतिरेकेत चतुरूप एव, तस्य सपक्षे सत्वं नास्ति, सपक्ष अभावात् इति कथयति। यद्भवद्भिः उक्तं हेतोः विषये, अन्वयव्यतिरेकी हेतुः इति यदुक्तं भवद्भिः, सः पञ्चरूप उपपन्नः एव यः भवति, सः सद्धेतुः इत्युच्यते। यदि तस्मिन् पञ्चरूपाणि न सन्ति, सः हेत्वाभासः इत्युच्यते, अहेतुः इति यावत्। किन्तु एषः नियमः केवलान्वयविषये केवलव्यतिरेकविषये नास्ति। केवलान्वयविषये तु सः चतुरूपोपन्न एव, तस्य चत्वारि एव रूपाणि। किमर्थं चत्वारि रूपाणि? चत्वारि रूपाणि चेदपि सः केवलान्वयी, सः सद्धेतुरेव इति तेषाम् अभिप्रायः। किमर्थं चत्वारि एव रूपाणि? तस्य विपक्षाद् वा अवृत्तिर्नास्ति। तत्र केवलान्वयविषये विपक्ष असत्वं नास्ति। यथा तत्र विपक्ष एव न भवति केवलान्वयविषये। प्रमेयत्वम् इति यदि उदाहरणं स्वीकुर्मः, तत्र प्रमेयत्व अभावः इति वयं वक्तुं न शक्नुमः। केवलव्यतिरेकविषयेपि तथैव। सः अपि चत्वारि रूपाणि एव तस्य केवलव्यतिरेकिणः। तस्य सपक्ष सत्वं नास्ति। यतः सपक्ष एव नास्ति तस्य केवलव्यतिरेकिणः, व्यतिरेक एव तस्य अस्ति, अन्वयः नास्ति तस्य इत्यतः सपक्षसत्वमेव नास्ति। किमर्थं नास्ति? सपक्ष एव तस्य न भवति। अत्र आङ्ग्लभाषायां तस्य सर्वस्य व्याख्यानं कृतमस्ति, पठितुं शक्नुमः। पूर्वमेतदस्माभिः पठितमस्ति। के पुनः पक्षसपक्षविपक्षाः इति सः प्रश्नं स्वीकरोति। एतदस्माभिः पठितमेव अस्ति, पुनः स्पष्टीकुर्मः। उच्यन्ते के पुनः पक्षसपक्षविपक्षाः उच्यन्ते। सन्दिग्धसाध्यधर्मा धर्मी पक्षः। यत्र साध्यं सन्दिग्धमस्ति, सः पक्षः इति उच्यते। सन्दिग्धसाध्यधर्मा धर्मी पक्षः। धर्मी नाम धर्मः अस्य अस्ति इति धर्मी। कः धर्मः अस्ति अत्र? सन्दिग्धसाध्यरूपः धर्मः अत्र अस्ति। पक्षे नाम पर्वते वह्निः सन्दिग्धः अस्ति, अतः सः पक्षः इति उच्यते। सन्दिग्धसाध्यधर्मा कः? पर्वतः, सः धर्मी, सः पक्षः इत्युच्यते। यथा धूमानुमाने पर्वतः, धूमानुमाने पर्वतो वह्निमान् धूमात् इत्यनुमाने पर्वतः, सः पक्षः। तत्र साध्यं वह्निः सन्दिग्धः अस्ति, धूमा एव दृश्यते, वह्निः अस्ति वा न वा इति सन्दिग्धमस्ति, सन्देहः। अतः अनुमानं क्रियते पर्वतो वह्निमान्। किमर्थं? धूमा इति। निश्चितसाध्यधर्मा धर्मी सपक्षः, यथा तत्रैव महानसः।
यत्र साध्यं निश्चितमस्ति सः सपक्षः इति उच्यते। निश्चितसाध्यधर्मा धर्मी सपक्षः। यथा तत्रैव महानसः। पाकशालायां निश्चितमस्ति अग्निः अस्ति इति अस्माभिः निश्चितमस्ति। साध्यं निश्चितं साध्यः वह्निः। निश्चितसाध्यधर्मी कः? सः महानसः। तस्य नाम किं? सपक्षः। विपक्षस्तु निश्चितसाध्याभाववान्। तत्र कश्चन मुद्रणदोषः अस्ति। साध्याभाववान् इति भवितव्यम्। धर्मी यथा तत्रैव ह्रदः इति। विपक्षः कः भवति? साध्याभावः यत्र निश्चितः अस्ति सः विपक्षः भवति। ह्रदे जलाशये साध्यरूपवह्नेः अभावः निश्चितः एव अस्ति, स्पष्टमेव दृश्यते। जलाशये कदापि अग्निः न भवति, अतः सः निश्चितसाध्याभावः विपक्षः इति उच्यते। एतावता अन्वयव्यतिरेकि केवलान्वयी केवलव्यतिरेकिणः त्रयोऽपि दर्शिताः। तदेवम् अन्वयव्यतिरेकि केवलान्वयी केवलव्यतिरेकिणः त्रयोऽपि दर्शिताः। एते त्रयः दर्शिताः। अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी इति दर्शिताः। अतः अन्ये हेत्वाभासाः। एतद्विहाय अवशिष्टाः सर्वेऽपि हेत्वाभासाः इति न्यायशास्त्रे उच्यते। के ते हेत्वाभासाः? ते च असिद्ध विरुद्ध अनैकान्तिक प्रकरणसम कालात्ययापदिष्ट भेदा पञ्चैव इति पञ्च हेत्वाभासाः न्यायशास्त्रे उच्यन्ते। ते के पञ्च? असिद्धः विरुद्धः अनैकान्तिकः प्रकरणसमः कालात्ययापदिष्टः इति पञ्च हेत्वाभासाः इति न्यायशास्त्रे उच्यते। तत्र हेत्वाभासपदस्य कः अर्थः इति अत्र आङ्ग्लव्याख्याने यदि वयं पश्यामः, हेत्वाभास इति पदस्य द्विधा व्याख्यानं भवति। हेतोः आभासः, तस्य अर्थः हेतुदोषः इति। हेतोः आभासः नाम हेतुरिव दृश्यते किन्तु हेतुर्न, सः हेतुदोषः इति उच्यते। यदि हेतुवदाभासन्ते इति वयं व्याख्यानं कुर्मः, नाम द्विधा व्याख्यानमस्ति तत्र। केचन हेतोः आभासाः भवन्ति, केचन हेतुवदाभासन्ते, ते हेत्वाभासाः दुष्टहेतवः इत्यर्थः। अतः हेत्वाभास इति पदस्य द्विधा व्याख्यानं हेतोः आभासः हेतुवदाभासः। हेतोः आभासः इत्युक्ते हेतुदोषः इत्युच्यते। हेतुवदाभास इत्यस्य दुष्टहेतुः इत्युच्यते। ते के पञ्च इत्युक्ते असिद्धिः विरुद्धः अथवा विरोधः अनेकान्तः अथवा व्यभिचारः प्रकरणसमः अथवा सत्प्रतिपक्षः कालात्ययापदिष्टः अथवा बाधः। तत्र अत्र अस्माभिः द्रष्टव्यं पूर्वं किम् उक्तं? पञ्चहेत्वाभासाः इत्युक्तम्। असिद्ध विरुद्ध अनैकान्तिक प्रकरणसम कालात्ययापदिष्ट भेदात् पञ्चैव। अत्र असिद्धः विरुद्धः अनैकान्तिकः प्रकरणसमः कालात्ययापदिष्टः इति वदन्ति। तत्र अस्माभिः भेदः अवगन्तव्यः। असिद्धः इत्यत्र उक्तम्। हेतुः असिद्धः, हेतुः विरुद्धः, हेतुः अनैकान्तिकः, हेतुः प्रकरणसमः, हेतुः कालात्ययापदिष्टः इति उच्यते। यदि एवं वदामः, अत्र अग्रे यदि भवन्तः पश्यन्ति,
असिद्धिः इति उक्तम्। अयम् असिद्धिः दोषः। अत्र भेदः भवद्भिः अवगतः इति भाति। एतादृशं यदा उच्यते असिद्धिः इति सः दोषः। विरोधः इति दोषः। यः विरोधयुक्तः भवति सः विरुद्धः इति उच्यते। अनैकान्तः सः दोषः। प्रकरणसमत्वं दोषः। कालात्ययापदेशः दोषः। बाधः इति उच्यते। अयं बाधः हेत्वाभासः सः दोषः। यः दोषयुक्तः सः बाधितः। तदेव अत्र उक्तं कालात्ययापदिष्टः अथवा बाधितः तत् पर्यायपदम्। प्रकरणसमः सत्प्रतिपक्षः इति पर्यायपदम्। सत्प्रतिपक्षितः इति वक्तुं शक्यते। एवं पञ्चहेत्वाभासाः अत्र उक्ताः। अग्रिमेषु पुटेषु स्पष्टीभविष्यति इतोपि के के हेत्वाभासाः कथं हेत्वाभासाः भवन्ति इति अत्रैव इदानीं वदिष्यति। प्रथमः हेत्वाभासः स्वीक्रियते। तत्र असिद्धः त्रिविधः। प्रथमः यः हेत्वाभासः उक्तः सः असिद्धः। असिद्धः इति तस्य नाम। सः हेत्वाभासः त्रिविधः। आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धः इति। वयमिदानीं हेत्वाभासान् पश्यन्तः स्मः। तत्र हेत्वाभासेषु पञ्चहेत्वाभासाः उक्ताः। असिद्धः, विरुद्धः, अनैकान्तिकः, प्रकरणसमः, कालात्ययापदिष्टश्च इति पञ्चहेत्वाभासाः। प्रथमः यः हेत्वाभासः अस्ति असिद्धः इति सः त्रिविधः इति नैयायिकाः कथयन्ति। आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धः इति त्रिविधः असिद्धः। तत्र प्रथमः असिद्धः आश्रयासिद्धः। तत्र असिद्धः त्रिविधः। आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धः इति। आश्रयासिद्धो यथा गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत्। अत्र गगनारविन्दम् आश्रयः स च नास्ति एव। अत्र सः अनुमानं करोति। उदाहरणम् आश्रयासिद्धस्य गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इति अनुमानं कश्चित् करोति। सः एतद् आश्रयासिद्धस्य उदाहरणम्। गगनारविन्दं गगनकुसुमं सुरभि सुगन्धयुक्तम् अस्ति। कथम्? अरविन्दत्वात्। कुसुमम् इत्यतः अरविन्दम् इत्यतः तत् सुरभि भवेत् खलु, सुगन्धयुक्तं भवेत् खलु। कथम्? सरोजा अरविन्दवत्। सरोवरे यद् अरविन्दमस्ति तत् सुगन्धयुक्तमस्ति, अतः गगनारविन्दमपि सुगन्धयुक्तमेव इति कश्चित् मूर्खः अनुमानं करोति। गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इति कश्चित् अनुमानं करोति। अत्र आश्रयः कः? गगनारविन्दम् आश्रयः, पक्षः। गगनारविन्दम् इति आश्रयः तस्य नास्ति एव। गगनकुसुमम् इति नास्ति एव खलु इति अस्माभिः लौकिकव्यवहारेऽपि उच्यते। किमपि अस्माभिः न प्राप्तं चेत् किं तदुच्यते? गगनकुसुमम् अस्ति इति अस्माभिः उच्यते। अतः न्यायशास्त्रेऽपि तदेव स्वीकृतम्। गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत्। अत्र गगनारविन्दम् आश्रयः तत्तु नास्ति एव। गगनकुसुमम् इति किमपि नास्ति, तत्सर्वं काल्पनिकमेव। एवम् एषः आश्रयासिद्धः। आश्रयः एव असिद्धः, सः आश्रयासिद्धः इति उच्यते।
द्वितीयः स्वरूपासिद्धः। स्वरूपासिद्धो यथा शब्दः अनित्यः चाक्षुषत्वात् घटवत्। अत्र चाक्षुषत्वं हेतुः, स च शब्दे नास्त्येव तस्य श्रावणत्वात्। एतदपि सरलमेव अस्ति। स्वरूपासिद्धः, स्वरूपमेव असिद्धम्। यथा शब्दः अनित्यः चाक्षुषत्वात् घटवत् इत्यनुमानम्। शब्दः अनित्यः, तत् सत्यं, वयं जानीमः। शब्दः श्रूयते, किञ्चित् अनन्तरं सः न श्रूयते, सः अनित्यः। कथं? चाक्षुषत्वात्। अत्र हेतुः उक्तः खलु, सः सम्यक् नास्ति। चाक्षुषत्वात् यदि दृश्यते सः अनित्यः इति वक्तुं न शक्यते खलु। शब्दः दृश्यते अतः अनित्यः, दृश्यते इत्यतः शब्दः अनित्यः इति वक्तुं वयं न शक्नुमः। सः उदाहरणं किं दर्शयति? घटवत्। घटः दृश्यते खलु, अतः सः अनित्यः इति वत् सः वदति, तथा वक्तुं न शक्यते। सः स्वरूपासिद्धः। कथं स्वरूपासिद्धः? अत्र हेतुः कः? चाक्षुषत्वं हेतुः। चाक्षुषत्वम् इति हेतुः नाम चक्षुरिन्द्रिय विषयत्वं। किन्तु शब्दः चक्षुरिन्द्रिय विषयः न, श्रोत्रेन्द्रिय विषयः। शब्दं वयं शृणुमः, न तु द्रष्टुं शक्नुमः। अतः यः हेतुः उक्तः चाक्षुषत्वम् इति, सः स्वरूपासिद्धः, तस्य स्वरूपमेव असिद्धम्। चाक्षुषत्वं कस्य विषये वक्तुं शक्येत? घटविषये वक्तुं शक्येत, किन्तु शब्दविषये चाक्षुषत्वं वयं वक्तुं न शक्नुमः। अत्र चाक्षुषत्वं हेतुः, स च शब्दे नास्ति एव। किमर्थं? तस्य श्रावणत्वात्। सः श्रोत्रेन्द्रिय विषयः, न तु चक्षुरिन्द्रिय विषयः। इदानीं द्वयम् उक्तम्। आश्रयसिद्धः उक्तः, स्वरूपासिद्धः उक्तः। इदानीं व्याप्यत्वासिद्धं वदति। सः व्याप्यत्वासिद्धः पुनः द्विविधः। एकः व्याप्तिग्राहकप्रमाणाभावात्, अपरः उपाधिसद्भावात्। व्याप्यत्वासिद्धः द्विविधः। कथं द्वैविध्यं तस्य? एकः व्याप्तिग्राहकप्रमाणाभावात्। एकविधः व्याप्यत्वासिद्धः कथं? व्याप्तिग्राहकप्रमाणं नास्ति चेत् सः व्याप्यत्वासिद्धः। अपरः कीदृशः? उपाधिसद्भावात्। उपाधिः अस्ति चेदपि सः व्याप्यत्वासिद्धः भवति। न्यायशास्त्रे प्रसिद्धमुच्यते सोपाधिको हेतुः व्याप्यत्वासिद्धः इति। उपाधिः नाम कः इति अत्रैव वयं पश्यामः। अग्रे अस्ति अत्र उपाधिलक्षणम्। अतः व्याप्यत्वासिद्धः द्विविधः। कथं? व्याप्तिग्राहकप्रमाणाभावात् व्याप्यत्वासिद्धः। अन्यः प्रकारः उपाधिसद्भावात् व्याप्यत्वासिद्धः। न्यायशास्त्रे उच्यते सोपाधिको हेतुः व्याप्यत्वासिद्धः इति प्रसिद्धमस्ति। कथं प्रथमविधः व्याप्तिग्राहकप्रमाणाभावात् व्याप्यत्वासिद्धः इत्युक्ते तत्र वदन्ति, तत्र प्रथमो यथा यत् सत् तत् क्षणिकं, यथा जलधरः, संश्च शब्दादिः। अत्र अनुमानं कृतं, यत् सत् तत् क्षणिकं, यथा जलधरः, संश्च शब्दादिः इत्यनुमानम्। एतत् प्रसिद्धम् अनुमानमस्ति। यत् सत्, यः सन्पदार्थः अस्ति सः क्षणिकः, यथा जलधरः। मेघः यथा अस्ति सः सत्पदार्थः विद्यमानः, सः क्षणिकः। कथं? यथा जलधरः इति उदाहरणम्। सन् च शब्दादिः, शब्दः अपि सन्, अतः शब्दः क्षणिकः इति तेषाम् अनुमानम्। किन्तु अत्र सत्त्वक्षणिकत्वयोः व्याप्तिग्राहकं प्रमाणमस्ति इति
इति वक्तुं न शक्यते। अत्र किमुक्तं यत् सत् तत् क्षणिकम् इति अनुमान यथा जलधरः इति अनुमानप्रयोगः कृतः। सत् नाम सन् यः अस्ति सः पक्षः, क्षणिकत्वं तत्र साधनीयम्। सत्त्वक्षणिकत्वयोः व्याप्तिः गृहीतव्या। यत्र यत्र सत्त्वं तत्र तत्र क्षणिकत्वम् इति व्याप्तिः अस्माभिः गृहीतव्या। सत्त्वक्षणिकत्वयोः व्याप्तिः। तादृशं प्रमाणं किमपि नास्ति। किमर्थं नास्ति? सोपाधिकतया तस्य व्याप्यत्वासिद्धौ उच्यमानाय क्षणिकत्वम् अभ्युपगतं स्यात्। तस्य उपाधिः इति कश्चित् अस्ति। उपाधिः अस्ति इत्यतः व्याप्यत्वासिद्धिः अस्माभिः उच्यते। तदनन्तरं क्षणिकत्वं ज्ञायते। सा उपाधिः नाम का इति अग्रे अत्रैव स्पष्टी भविष्यति। साध्य व्यापकत्वे सति साधन अव्यापकत्वम् उपाधेः लक्षणम्। अतः अत्र अस्माभिः किम् अवगन्तव्यम् इत्युक्ते व्याप्यत्वासिद्धत्वं कथं व्याप्तिग्राहकप्रमाणं नास्ति चेत् तद् व्याप्यत्वासिद्धम्। अत्र सत्त्वक्षणिकत्वयोः व्याप्तिग्राहकं प्रमाणं नास्ति। अतः अयं व्याप्यत्वासिद्धः। यत् सद् तत् क्षणिकमिति, यत्र यत्र सत्त्वं तत्र तत्र क्षणिकत्वमिति व्याप्तिग्राहकं प्रमाणम् अस्माकं समीपे किमपि नास्ति। अतः अयं व्याप्यत्वासिद्धः। अन्यविध व्याप्यत्वासिद्धः कथम् इत्युक्ते उपाधिसद्भावात्। उपाधिः अस्ति चेदपि सः व्याप्यत्वासिद्धः। तत् कथम् इति वदन्ति। द्वितीयो यथा क्रत्वन्तरवर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् क्रतुबाह्यहिंसावत्। आदौ पंक्तिं पठामि। अत्र अधर्मसाधनत्वे हिंसात्वं न प्रयोजकम्, किन्तु निषिद्धत्वमेव प्रयोजकम्। उपाधिरिति यावत्। तथा हि साध्य व्यापकत्वे सति साधन अव्यापकः उपाधिः इति उपाधिलक्षणम्। तच्च अस्ति निषिद्धत्वे। निषिद्धत्वं हि साध्यस्य व्यापकम्। यतः यत्र यत्र अधर्मसाधनत्वं तत्र तत्र निषिद्धत्वम् अस्ति। एवं साधनं हिंसात्वं न व्याप्नोति निषिद्धत्वम्। न हि यत्र यत्र हिंसात्वं तत्र तत्र निषिद्धत्वम्। यज्ञीयहिंसायां निषिद्धत्व अभावः। तदेवं निषिद्धत्वस्य उपादेः सद्भावात् अन्यप्रयुक्त व्याप्त्युपजीवि हिंसात्वं व्याप्यत्वासिद्धमेव इति सः अत्र वक्तिः पंक्तिः वदति। विषयः तु बहु सरलः अस्ति। पंक्तयः अधिकाः सन्ति तावदेव। द्वितीयः व्याप्यत्वासिद्धः कीदृशः? उपाधिसद्भावात् व्याप्यत्वासिद्धः। उपाधिः अस्ति चेदपि सः व्याप्यत्वासिद्धः भवति। तत् कथम् इति पश्यामः। अनुमानं कुर्वन्ति। क्रत्वन्तरवर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् क्रतुबाह्यहिंसावत् इति अनुमानं कुर्वन्ति। क्रत्वन्तरवर्तिनी हिंसा, यज्ञे या हिंसा क्रियते सा अधर्मसाधनं, तेन अधर्मः भवति। हिंसात्वात्, हिंसा खलु, क्रतुबाह्यहिंसावत्। यज्ञात् बहिः या हिंसा क्रियते सा तु अधर्मं साधयति। अतः यज्ञे या हिंसा क्रियते सापि अधर्मसाधनम् इति कश्चित् अनुमानं करोति। तत्र उच्यते अत्र अधर्मसाधनत्वे हिंसात्वं न प्रयोजकम्। अधर्मः यः साध्यते तत्र हिंसा प्रयोजिका नास्ति, किन्तु निषिद्धत्वमेव प्रयोजकम्। उपाधिरिति यावत्। सा एव उपाधिः। वयं चिन्तयामः हिंसा कृता चेत् अधर्मः इति चिन्तयामः, किन्तु तथा नास्ति। अधर्मसाधनत्वे हिंसात्वं न प्रयोजकम्, किन्तु निषिद्धत्वमेव प्रयोजकम्। क्रतुबाह्यहिंसावत्। क्रतुबाह्य, यज्ञात् बहिः यदा हिंसा क्रियते तेन अधर्मः भवति इति निषेधः अस्ति अस्माकं शास्त्रेषु। किन्तु क्रतु अन्तर्वर्तिनी हिंसा, यदि यज्ञे हिंसा क्रियते सा अधर्म, तेन तस्य निषेधः न कृतः शास्त्रे।
अतः अधर्मसाधनत्वे हिंसात्वं न प्रयोजकम्। अधर्मः जायते हिंसाद्वारा इति न वक्तुं शक्यते, किन्तु निषिद्धत्वमेव। यदि शास्त्रेण निषिद्धमस्ति तदेव अधर्मे प्रयोजकम्। यज्ञेषु या हिंसा क्रियते सा शास्त्रेण निषिद्धा नास्ति। अतः अधर्मसाधनं कदा भवति, क्रतुबाह्यहिंसा या भवति सा या निषिद्धा अस्ति तदेव प्रयोजकं भवति। किं तर्हि उपाधिलक्षणम् इत्युक्ते साध्यव्यापकत्वे सति साधन अव्यापकम् उपाधिलक्षणम् तच्च अस्ति निषिद्धत्वे। निषिद्धत्वे एतद् उपाधिलक्षणमस्ति। साध्यं किम् अत्र अधर्मसाधनत्वं साध्यम्। साध्यव्यापकत्वे सति साधन अव्यापकम्। साधनं किम् हिंसात्वम्। निषिद्धत्वदेव सः निरूपयति। निषिद्धत्वं हि साध्यस्य व्यापकम्। निषिद्धत्वं यदस्ति साध्यस्य व्यापकं तद्। अधर्मसाधनं यत् साध्यमस्ति तस्य व्यापकमस्ति तद् निषिद्धत्वम्। यतः कथं निषिद्धत्वं, का व्याप्तिः तत्र, यत्र यत्र अधर्मसाधनत्वमस्ति तत्र तत्र निषिद्धत्वमस्ति। यत्र यत्र निषिद्धत्वम् इति यत्र वयं चिन्तयामः तत्सर्वम् अधर्मसाधनम् इति वयं जानीमः एव। निषेधः कृतः शास्त्रेण इत्यस्य कः अर्थः, तेन अधर्मः भवति इत्येव अर्थः। अतः तत्र व्याप्तिः गृहीता। एवं साधनं हिंसात्वं न व्याप्नोति निषिद्धत्वं, किन्तु यज्ञहिंसा विषये निषिद्धत्वं नास्ति। अतः साधनं यदस्ति हिंसात्वं तद् यज्ञहिंसा विषये न भवति। तत्र साधनं हिंसात्वं निषिद्धत्वं न व्याप्नोति। किमर्थं तथा इत्युक्ते सः कथयति, न हि यत्र यत्र हिंसात्वं तत्र तत्र निषिद्धत्वम् इति नास्ति। हिंसा यत्र यत्र अस्ति तत्र निषेधः इति वक्तुं न शक्नुमः। यतः यज्ञीयहिंसायां निषिद्धत्व अभावः। यज्ञीयहिंसायां निषेधः नास्ति। अतः निषिद्धत्वस्य उपादेः सद्भावात् अन्यप्रयुक्तव्याप्त्युपजीवि हिंसात्वं व्याप्यत्वात् सिद्धमेव। अत्र साध्यव्यापकत्वे सति साधन अव्यापकत्वरूप उपाधिः निषिद्धत्वे अस्ति इति कारणतः एतदनुमानं समीचीनं नास्ति। कृत्वन्तर्वर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् क्रतुबाह्यहिंसावत् इति अनुमानं प्रयोक्तुं न शक्यते। किमर्थं, व्याप्यत्वात् सिद्धत्वात् इति अत्र पर्यन्तम् अस्माभिः ज्ञातव्यम्। अयं व्याप्यत्वात् सिद्धः। किमर्थम्, उपाधिसद्भावात्। उपाधिः अस्ति इत्यतः अयं व्याप्यत्वात् सिद्धः। कः उपाधिः, साध्यव्यापकत्वे सति साधन अव्यापकम्। अत्र कः उपाधिः अनुमाने, निषिद्धत्वम् इति उपाधिः। अतः अयं हेतुः हिंसात्वं व्याप्यत्वात् सिद्धः इत्यतः इदम् अनुमानं प्रयोक्तुं न शक्नुमः। उक्तेषु विषयेषु कोऽपि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति, अन्यथा उपसंहरामः, समयः जातः। हरि ओम् महोदय। नमस्ते। हित्वावस्य पञ्चविभक्तिः भवति असिद्ध विरुद्ध आदि, परन्तु हित्वावस्य लक्षणः कः, का नाम हेत्वाभासः? हेत्वाभास लक्षणम् उक्तं खलु, पूर्वमेव दर्शयामि अत्रैव पुस्तके। हेतुवद् आभासन्ते अथवा हेतोः आभासः इति लक्षणं द्विधा उक्तम्। अत्र दर्शितमस्ति अस्मिन् व्याख्याने। हेतोः आभासः हेत्वाभासः अथवा हेतुवद् आभासते इति हेत्वाभासः इति द्विधा तस्य व्याख्यानं क्रियते न्यायशास्त्रे। हेत्वाभासः द्विधा भवति सामान्यतः। कश्चित् हेतोः आभासः भवति, नाम हेतुदोषः।
आभासः इव भाति हेतुरिव भाति न तु हेतु सः हेतु दोषः न हेतुवत् आभासन्ते नाम हेतुः इव दृश्यते सः हेत्वाभासः हेतोः आभासः इत्युक्ते हेतु दोषः ये दोषाः भवन्ति हेतोः ते अपि हेत्वाभासः इति द्विधा तस्य व्याख्यानं भवति धन्यवादः धन्यवादः मङ्गलश्लोकेन समापयामः बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेष धन्यवादः शुभदिनम्